इदानीं तावत् काव्यतत्त्वेषु अलङ्कारविषये किमपि नवीनं विचारितमस्ति तदेव अहम् अस्मिन् व्याख्याने उपस्थापयामि। अलङ्कारतत्त्वं प्रायेण सर्वैरपि आलङ्कारिकैः स्वीकृतं। तत्र पुनः भरतमुनिः नाट्यशास्त्रे चत्वारः अलङ्काराः प्रतिपादयति। तत्र उपमारूपकं चेति यमकं दीपकं तथा इत्येवं प्रकारेण। ततः परम् आचार्येण दण्डिना अनेके अलङ्काराः समुद्भाविताः स्वकीये काव्यलक्षणादर्शग्रन्थे। भामहाचार्यैः भामहालङ्कारे एवञ्च उद्भटाचार्यैः काव्यालङ्कारसारसङ्ग्रहे स्वकीये अलङ्काराः अत्यन्तं विस्तरेण विवेचिताः सन्ति। तदनन्तरं वामनाचार्येण काव्यालङ्कारसूत्रवृत्तौ एवञ्च रुद्रटाचार्येण स्वकीये काव्यालङ्कारे अलङ्काराणां विवेचनं विधीयते। एष खलु क्रमः वर्तते अलङ्कारसम्प्रदायस्य आचार्याणां। दण्डिनः प्रारभ्य एवञ्च रुद्रट्पर्यन्तं ये च आचार्याः सन्ति ते सर्वेपि आलङ्कारिकाः सन्ति। अतएव अलङ्कारात्मवादः तैः स्वीकृतः। तदनन्तरम् आगच्छति पुनः आचार्य आनन्दवर्धनेन प्रवर्तितः ध्वनिसिद्धान्तः। ध्वनिः काव्यात्मा, ध्वनिः व्यङ्ग्यप्राधान्ये ध्वनिः। यत्र व्यङ्ग्यार्थस्य प्राधान्येन चमत्कारकारिता भवति तत्र पुनः ध्वनिः भवति। स चासौ ध्वनिः आचार्य आनन्दवर्धनेन काव्यात्मत्वेन प्रतिष्ठापितः। तो अलङ्कारस्य काव्यात्मता तदनन्तरम् अस्माकीने अस्मिन् समये एतस्यां शताब्द्याम् आचार्येण सनातनकविना रेवाप्रसादद्विवेदिना स्वकीये काव्यालङ्कारकारिका इत्यस्मिन् ग्रन्थे विस्तरेण काव्यस्य अलङ्कारात्मता प्रतिष्ठापिता अस्ति। अलङ्कारशब्दस्य अनेकाः व्युत्पत्तयः उपलभन्ते परम्परायाम्। अलङ्कृतिरलङ्कारः, अलङ्करणमलङ्कारः, अलमित्येव अलङ्कारः, अलं भावो ह्यलङ्कारः। एताः व्युत्पत्तयः अलङ्कारस्य काव्यात्मतायाः प्रतिष्ठापिकाः। किन्तु ध्वनिवादिभिः करणव्युत्पत्तिर्या विहिता अलङ्कृते अनेन इति अलङ्कारः अनेन अलङ्कारस्य काव्यात्मता बाध्यते। अत एव ध्वनिवादिभिः अलङ्कारशब्दस्य तिरस्कारः विहितः करणव्युत्पत्तिरूपत्वेन। तस्य तावत् निराकरणं विधीयते सनातनकविभिः आचार्य रेवाप्रसादद्विवेदिभिः। तेषां मते अलङ्कारस्य किमपि नवीनं स्वरूपं समुद्भावितम् अस्ति। अलङ्कारः विषये ते कथयन्ति यत् अलङ्कारस्य लक्षणं तैः उद्भाव्यते। अलं भावो ह्यलङ्कारः स च सौन्दर्य तत्कृतो विभक्तात्मा विभुर्जीव ब्रह्मणोश्चिद्घनो यथा। अलं भावो ह्यलङ्कारः, अलमित्येव अलङ्कारः इत्यस्ति तेषां कापि व्युत्पत्तिः। अलं शब्दस्य तावत् अमरकोशे अनेकाः व्युत्पत्तयः उपलभन्ते। तत्र कथयति कोशकारः अलं भूषणपर्याप्तिः शक्तिवारणवाचकम् इत्येते अर्थाः अलं पदस्य वर्तन्ते। अलमिति अलभूषणे धातुः एकः वर्तते। अलङ्कृतां कन्यां प्रयच्छेत इति भूषणार्थे तत्र प्रयुक्तः। अल इति प्रत्याहारः वर्तते। सम्पूर्णस्यापि वर्णसमाम्नायस्य तावत् प्रतीकरूपेण परिस्थितः। अल प्रत्याहारे समेषामेव स्वराणां समेषामेव व्यञ्जनानां
वर्णसमाम्नाये चतुर्दशमाहेश्वरसूत्ररूपेण प्रतिष्ठिते संगृह्यन्ते। अतएव संपूर्णस्यापि वर्णसमाम्नायस्य पर्याप्ततायाः प्रतीकरूपेण अलप्रत्याहारः अस्माभिर्गृह्यते। अनेनापि पर्याप्तता पूर्णता तत्र प्रमाणी भवति। अलमिति पदं यद्यपि अव्ययं वर्तते तथापि अग्निपुराणकारेण ब्रह्मवाचकत्वेन गृह्यते। तत्र पुनः एका कारिका वर्तते, अक्षरं परमं ब्रह्म सनातनमलं विभुं वेदान्तेषु वदन्त्येकं चैतन्यं ज्योतिरीश्वरम् इत्येषा कारिका समुपलभ्यते अग्निपुराणस्य संस्करणे। तत्र पुनः प्रकाशिते साहित्यदर्पणस्य परिशिष्टे। सैषा कारिका तत्र पुनः अलम पदस्य ब्रह्मवाचकता स्वयमेव आगमकारेण साहित्यागमकारेण अग्निपुराणकारेण प्रतिष्ठापिता वर्तते। एवं प्रकारेण अलंकार शब्दे अलम पदस्य एते अर्थाः संपूर्णायामपि परंपरायां समुपलभन्ते। अत्र आचार्यचरणा कथयन्ति अलम भावो हि अलंकारः। अलमिति पर्याप्तता। कस्य पर्याप्तता? आनन्दस्य, चमत्कारस्य, आह्लादस्य पर्याप्तता। तत्र कथयन्ति आचार्याः न कान्तमपि निर्भूषं विभाति वनिताननम्। अतएव अलंकारः अपरिहार्यः। यावत् प्रभृति अलंकारस्य सन्निवेशो न जायते तावत् प्रभृति काव्ये अलम भावात्मकता नोत्पद्यते। अलम भावात्मकता च कस्य? आनन्दस्य, आह्लादस्य, यस्य कृते यस्य प्राप्तये सहृदयाः काव्याध्ययने प्रवर्तिताः भवन्ति। एवञ्च अलम भावो हि अलंकारः स च सौन्दर्य तत्कृतोः। विभक्तात्मा यथा एक एव आत्मा समष्टिरूपेण ब्रह्मणि स्थितः स एव आत्मा व्यष्टिरूपेण जीवेषु प्रतिष्ठितः संदृश्यते। उभयोरपि स्वरूपं न भिन्न भिन्नं समानमेव स्वरूपं। भेदस्तु व्यष्टिसमष्टिरूपेण समष्टिव्यष्टिरूपेण अस्माभिः तत्र गृह्यते। एवं प्रकारेण यत् सौन्दर्यं वर्तते, यः अलम भावः वर्तते, स चासौ अलम भावः सर्वेष्वपि काव्यतत्त्वेषु समानरूपेण अनुस्यूतः। रसस्यापि अलम भावात्मकता, अलंकारस्यापि अलम भावात्मकता, गुणस्यापि अलम भावात्मकता, एते सर्वेपि अलम भावात्मकतां जनयन्ति शब्दार्थरूपिणी काव्य शरीरे। अतएव यत्र कुत्रापि अलम भावात्मकता वर्तते तत्र पुनः अलंकार पदवाच्यता इति तु आचार्यचरणाः स्वीकुर्वन्ति। अतः पुनः एते कथयन्ति यत् रसः काव्यात्मतां न लभते। कस्तत्र हेतुः? यतो हि रसः नास्ति काव्यधर्मः। रसः तु सहृदयस्य धर्मः वर्तते। रसानुभूतिः सहृदये जायते। तेन तावत् रसस्य काव्यात्मता कथं स्वीक्रियते? तो यैः काव्यात्मता स्वीक्रियते ते पुनः रसस्य अभिव्यंजिका या सामग्री विभावानुभाव व्यभिचारी रूपेण प्रतिष्ठिता वर्तते, परिकल्पिता वर्तते कविभिः। सा पुनः शब्दार्थ रूपिणी काव्ये संदृश्यते। न पुनः आनंदैक रूपः रसः काव्ये संप्रतिष्ठितः दृश्यते। स चासौ रसः सहृदयानां चेतसि प्रतीयते। तो काव्ये किं तावत् प्रतिष्ठितम् इति यदि प्रश्नः विधीयते तर्हि सनातनकवयः रेवाप्रसादद्विवेदिनः कथयन्ति यत् काव्ये अलंकारः एव धर्मतां याति। ते कथयन्ति प्रमेयमात्रनिष्ठत्वाद् अनयोरपि केवलः अलंकारो हि काव्यस्य धर्मतां याति मन्मते। अलंकारो हि काव्यस्य धर्मतां याति यतो हि असौ प्रमेयमात्र निष्ठः। अनयोः इति रसालंकारयोर्मध्ये एकस्तत्रास्ति रसः अपरश्च अलंकारः। अनयोर्मध्ये यः अलंकारः स एव काव्यरूपिणी
शब्दार्थरूपिणि काव्ये संप्रतिष्ठितः संदृश्यते। अतएव ते कथयन्ति काव्ये लंकार एवात्मा स एवास्मिन् स्थितो यतः अन्यकाय स्थितो धर्मः किमन्यत्रात्मतां भजेत। अतएव काव्ये लंकार एव आत्मा यतो हि तत्र स्थितः अलंकार एव आत्मतां भजते काव्यात्मतां भजते। यदि एवं न स्वीक्रियते रसस्य काव्यात्मता स्वीक्रियते तर्हि एका तत्र समस्या विप्रतिपत्तिः समुपजायते। सा चास्ति विप्रतिपत्तिः अन्यकायस्थितो धर्मः किमन्यत्रात्मतां भजेत। सहृदयस्थितः रसः काव्यात्मतां यदि भजते तर्हि पुनः अन्यकाये स्थितस्य धर्मस्य आत्मरूपेण स्वीकृतिर्भवति, तेन च महती समस्या उपजायते। तो अन्यकायस्थितः धर्मः यथा अन्यस्य आत्मतां न भजते तथैव सहृदये स्थितः रसः काव्यात्मतां न भजते। काव्ये स्थितः अलंकारः एव काव्यात्मतां भजते इत्यस्ति तेषां सिद्धान्तः। यदि स्वीक्रियते रसस्य काव्यात्मता तर्हि का पुनः तत्र समस्या समुपजायते। तो ते कथयन्ति आचार्यचरणाः न हि देवदत्तशरीरस्थेन आत्मना यज्ञदत्त आत्मवान् इति उदीर्यते। एवञ्च सहि देवदत्तशरीरस्थ एव धर्मो येन असौ एवम् उच्यते। एवं सति सामाजिकस्थितेन रसेन काव्यस्य सात्मत्वं निरुपपत्तिकमेव। सामाजिकस्थितेन रसेन काव्यस्य सात्मकत्वं निरुपपत्तिकमेव। येन च सोपपत्तिकं सो अलंकार एव काव्यकाये कृतस्थितिः। तो काव्यकाये कृतस्थितिः अलंकारे एव काव्यात्मतां भजते। ते पुनः कथयन्ति अस्मिन्नेव विषये एवं सति यदि रसस्य काव्यात्मता स्वीक्रियते तर्हि काव्यप्रतिपत्तिः समुपजायते। एवं सति न कोऽपि स्यान् मृतोऽस्मिन् मर्त्यभूतले। यदि अन्यकाये स्थितस्य धर्मस्य अन्यस्य काव्यात्मता यदि स्वीक्रियते तर्हि एवं सति न कोऽपि स्यान् मृतोऽस्मिन् मर्त्यभूतले यावत् सर्वेपि निष्प्राणाः न भवेयुः शरीरिणः। तो यावत् प्रभृति सर्वेपि शरीरिणः निष्प्राणाः न भवेयुः तावत् सति कोऽपि तावत् प्रभृति कोऽपि अस्मिन् मर्त्यलोके तावत् मृतः न स्यात्। क्योंकि अन्यकाये स्थितस्य आत्मनः अन्यस्मिन् आत्मता भविष्यति। एवं प्रकारेण समस्या उपजायते। अतएव रसः सहृदयस्थः तस्य काव्यात्मता न स्वीक्रियते। काव्ये पुनः रसाभिव्यंजिका सामग्री भवति। सा पुनः परवर्तिभिः आचार्यैः रसोक्तिरूपेण परिकल्पिता। कथयति च भोजराजः स्वभावोक्तिश्च वक्रोक्तिः रसोक्तिश्चेति वाङ्मयम्। एका तत्रास्ति स्वभावोक्तिः। स्वभावोक्तिश्च गुणानामुक्तिः माधुर्योजप्रसादाख्यानाम् इत्येतेषां दशसंख्याकानाम् अर्थ शब्दगुणानां दशसंख्यानाञ्च अर्थगुणानाम् उक्तिः सा स्वभावोक्तिः। द्वितीया तत्रास्ति वक्रोक्तिः। वक्रोक्तिपदेन अलङ्काराणाम् उपमारूपकादीनाम् अलङ्काराणाम् उक्तिः गृह्यते। एवं तृतीया तत्र वर्तते उक्तिः रसोक्तिः। रसोक्तिः रसस्य उक्तिः एवं न वक्तव्यं तत्र रसाय उक्तिः अर्थात रसाभिव्यञ्जनाय विभावानुभाव व्यभिचारिणाम् उक्तिः शब्दतया उपस्थापनं काव्ये भवति। अतएव रसस्य अभिव्यंजिका सामग्री काव्ये वर्तते न पुनः रसः काव्ये वर्तते। रसस्तु सहृदय धर्मः। अतएव रसस्य काव्यात्मता न स्वीकरणीया। आचार्यचरणाः रेवाप्रसादद्विवेदिनः पुनरपि कथयन्ति यत् ध्वनिवादिभिः अलङ्कारस्य वाच्यता स्वीकृता। तेषां तत्र आनन्दवर्धनस्य आचार्य आनन्दवर्धनस्य एका कारिका वर्तते। तत्र वाच्यप्रसिद्धो यः प्रकारैरुपमादिभिः बहुधा व्याकृतैः शून्यैः ततो नेह प्रतन्यते इत्येवं प्रकारेण। अतएव अलङ्कारस्तु वाच्यः इति कथयन्ति
तत्र ध्वनिवादिनः। अतएव अत्र पुनः ध्वन्यालोके तस्य विस्तारः अस्माभिर्न विधीयते, तस्य विषये अस्माभिर्विचारो न विधीयते। एते तु ध्वनिवादिनः ध्वनितत्त्वस्य व्यङ्ग्यार्थप्रधानत्वात्। एवञ्च अस्मिन् विषये सनातनकवयः कथयन्ति यत् अलङ्कारः स्वप्नेपि न वाच्यो भवति। यतो हि ते कथयन्ति वाक्यार्थ एवालङ्कारो वाक्यार्थं च समन्वयः पदार्थानां स संसर्ग मर्यादा मात्र गोचरः। अलङ्कारस्तु वाक्यार्थरूपः भवति, एवञ्च वाक्यार्थः स्वप्नेऽपि न वाच्यः। स्वयमेव आचार्येण मम्मटेन स्वयमेव तत्र उक्तं काव्यप्रकाशे अपदार्थोऽपि विशेषवपुः वाक्यार्थः समुल्लसतीति। अपदार्थः वाक्यार्थः समुल्लसतीति। स चासौ विशेषवपुः अपदार्थत्वेन विशेषवपुः। अतएव वाक्यार्थः कथमपि पदार्थतां न लभते। यदि पदार्थतां न लभते तर्हि तस्य वाच्यता भी न संभवति। अतएव ध्वनिवादिभिः अलङ्काराणां या वाच्यता स्वीकृता सा तु निरस्ता सनातनकविभिः आचार्यरेवाप्रसादद्विवेदिभिः। ते पुनः कथयन्ति अलम् उपमादिस्वरूपेऽपि वाच्यतां न स्पृशत्यसौ अन्यथा स्यादिवादिभ्यः केवलेभ्यश्चमत्कृतिः। उपमालङ्कारे चत्वारि तत्त्वानि भवन्ति। उपमेयः, उपमानं, वाचकः, इवादयः वाचकः, एवञ्च धर्मः। तत्र समानधर्मः सादृश्य संस्थापकः। साधर्मेण सादृश्यम् उपजन्यते उपमायां। तत्र पुनः एतानि चत्वारि तत्त्वानि यदा उपस्थितानि भवन्ति तर्हि पूर्णोपमा भवति। अतएव उपमायाः संसिद्धिः वाक्यार्थरूपेणैव भवति एतेषां पदार्थानां संसर्गेण। अतएव कथमपि उपमा वाच्यत्वेन न परिकल्पितुं शक्यते। यदि उपमायाः वाचकता स्वीक्रियते तर्हि इव इति सादृश्यवाचकस्य शब्दस्यैव प्रयोगेण भवेत् उपमायाः प्रतीतिः। किन्तु इवादीनां यथा सदृश सम इत्यादीनां वाचकानां प्रयोगमात्रेण, केवलमेतेषां प्रयोगमात्रेण उपमालङ्कारस्य कथमपि प्रतीतिर्न भवति। अतएव अलङ्कारः स्वप्नेऽपि न वाच्यः। एवं प्रकारेण आचार्यचरणैः स्वकीये ग्रन्थे काव्यालङ्कारकारिका इत्यस्मिन् स्वकीये ग्रन्थे अलङ्कारात्मवादः अत्यन्तं दृढतया अभिनवैः तर्कैः प्रतिष्ठापितः। एवञ्च ध्वनिवादिभिः अलङ्कारस्य वाच्यात्मता या स्वीकृता वर्तते तस्याः निराकरणं विधाय अलङ्कारस्य प्राधान्यं काव्ये प्रतिष्ठापितं। सर्वाण्यपि काव्यतत्त्वानि अलङ्कारवद्वाच्यानि भवन्ति। यतो हि सर्वैरपि अलम्भावात्मकता उपजन्यते। अलम्भावात्मकता यदा संजायते काव्ये तथा च भवति रसप्रतीतिः, आह्लादस्य, आनन्दस्य प्राप्तिः, अनुभूतिः। तस्य कृते सहृदयाः काव्याध्ययनविषये प्रवर्तमानाः, यस्य प्राप्तये सहृदयाः काव्याध्ययनविषये प्रवर्तमानाः सन्दृश्यन्ते। कारेण आचार्यचरणैः अलङ्कारपदे अलं विषये बहु विचारितं। किन्तु यः उत्तरार्धः वर्तते कार इति रूपेण तत्र प्रतिष्ठितः तस्यापि विषये आचार्यचरणाः विचारयन्ति। ते कथयन्ति कार इति स्वार्थकप्रत्ययः। ओम इत्येव ओंकारः, अहम् इत्येव अहङ्कारः, यथा तथैव अलम् इत्येव अलङ्कारः इति अस्ति तेषां कापि व्युत्पत्तिः। तो अलम् इत्येव अलङ्कारः इति तु अलङ्कारशब्दस्य व्युत्पत्तिः तैः प्रवर्तिता। वर्णात्कारः इत्यपि सूत्रं वर्तते। तेन सूत्रेण ककारः क इत्येव ककारः, ग इत्येव गकारः, तथैव
अहम इत्येव अहंकारः, ओम इत्येव ओंकारः, एवं प्रकारेणैव अलम इत्येव अलंकारः। अतः परं तैः अलंकारस्य काव्यात्मता या प्रतिष्ठापिता, ततः परं सनातन कविभिः एका अग्निपुराणे अभिनवा कारिका समुपलब्धा। तस्याः उल्लेखः अस्माभिः पूर्वमेव कृतं। कारिकायाः अक्षरं परमं ब्रह्म सनातनमलं विभुं वेदान्तेषु वदन्त्येकं चैतन्यं ज्योतिरीश्वरम् इत्येतद् वचनमग्निपुराणस्य आधारीकृत्य तैः अलम ब्रह्मवादः प्रतिष्ठापितः। अलंकारे अलम पदस्य ब्रह्मवाचकता, तदेव अलम ब्रह्मवादः साहित्यशास्त्रस्य कश्चन अभिनवः सिद्धान्तः प्रवर्तितः वर्तते। सचासौ सिद्धान्तः तार्कितः यतो हि ते कथयन्ति यत् समेषामेव शास्त्राणां तावद् मूलं यदि एक एव वर्तते, मूलं यदि एकमेव वर्तते, तर्हि कथं भविष्यति तेषां शास्त्राणां लक्ष्यं भिन्न भिन्नम्। यदा सर्वेषामेव शास्त्राणाम् आगमानां लक्ष्यं निःश्रेयससिद्धिः वर्तते, ब्रह्मणप्राप्तिरेव वर्तते, तथैव साहित्यशास्त्रस्यापि तावत् परिणतिः तादृशी अनुभूतिः एव जन्यते। तादृशीम् अनुभूतिम् एव साहित्यशास्त्रेण उपजन्यते। अतएव न भवति साहित्यशास्त्रस्य लक्ष्यं भिन्नं, साहित्यशास्त्रमपि तावत् ब्रह्मविद्यायाः प्रतिष्ठापिकं शास्त्रं वर्तते। अनेन संगतिश्च भवति अन्यैः शास्त्रैः सह साहित्यशास्त्रस्य। एवं प्रकारेण आचार्यचरणैः अपूर्वं महावाक्यम् अलम ब्रह्मवादरूपेण प्रतिष्ठापितम्। ते कथयन्ति वेदान्तानां प्रसिद्धमेव महावाक्यम् अहं ब्रह्मेति, यस्तावत् तस्यार्थः स एवास्यापि नूतनस्य महावाक्यस्य अलम ब्रह्मेति स्वरूपस्य। अलमिति वर्णमार्तिकायाः प्रत्याहारः अकारादारभ्य हकारं यावत् प्रसितायाः, य एव हकारान्तो वर्णसमाम्नाय प्रत्याहारस्यैव लकारात्मकस्त्रिवर्णप्रत्याहारः। एवं प्रकारेण अलम ब्रह्म इति सिद्धान्तः तैः प्रवर्तितः। इत्येवं विनिवेद्य अलङ्कारविषये यत्किमपि नवीनमुद्भावितं वर्तते काव्यालङ्कारकारिकायां सनातनकवीनां रेवाप्रसादद्विवेदिनां, तस्य विषये किञ्चित् विनिवेद्य अत्रैव सर्वेभ्यो प्रणामाञ्जलिं प्रदाय अहम् अत्रैव विरमामि। प्रणामाः।